ॐ श्री राघवेन्द्राय नमः। पूर्णबोधगुरुतीर्थपजोऽब्धिपारा कामारिमाक्ष विषमाक्षशिरःस्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्सु हंसा देवालिसेवितपराङ्घ्रिपयोजलग्ना जीवेशभेदगुणपूर्तिजगत्सु सत्त्वनीचोच्च भावमुखनक्रगणैः समेता दुर्वाद्यजापतिगिलैर्गुरुराघवेन्द्रवाग्देवता सरिदमो विमलीकरोतु। श्रीराघवेन्द्रः सकलप्रदाता स्वपादकञ्जद्वजभक्तिबद्धः अघाद्रिसंभेदनदृष्टिवज्रः क्षमा सुरेन्द्रोऽवतु मां सदाजम्। श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणाल्लब्धसमस्तसम्पत् देवस्वभावो दिविजद्रुमोऽयमिष्टप्रदो मे सततम् स भूयात्। भव्यस्वरूपो भव दुःखतूलसङ्घाग्निचर्यः सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेशो दुरत्यजोपप्लवसिन्धुसेतुः निरस्तदोषो निरवद्यवेशः प्रत्यर्थिमूकत्वनिदानभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निर्जितभव्यशेषः सन्तानसम्पत्परिशुद्धभक्तिविज्ञानवाग्देहसुपाटवादीन् दत्त्वा शरीरोत्थसमस्तदोषान् हत्वा सनोऽव्याद्गुरुराघवेन्द्रः यत्पादोदकसञ्चयः सुरनदीमुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत्प्रख्यातपुण्यावहः दुस्तापत्रगनाशनो भुवि महाबन्ध्यासु पुत्रप्रदो व्यङ्गस्वङ्गसमृद्धितो ग्रहमहापापापहस्तं श्रये यत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायितमानसाजे यत्पादपद्मपरिकीर्तनजीर्णवाचस्तद्दर्शनम् दुरितकाननदावभूतम् सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमद्भवदवर्धनः विजयीन्द्रकराब्जोत्थसुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो यतिराड्गुरुर्मे स्याद्भजापहः ज्ञानभक्तिसुपुत्रायुर्यशः श्रीपुण्यवर्धनः प्रतिवादिजगस्वान्तभेदचिह्नादरो गुरुः सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतश्रीशः समुपेक्षितभावजः अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते दजादाक्षिण्यवैराग्यवाक्पाटवमुखाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते अज्ञानविस्मृतिभ्रान्तिसंशयापस्मृतिक्षयाः तन्द्राकम्पवचः कौण्ठ्यमुखाजे चेन्द्रियोद्भवाः दोषास्तेनाशमायान्ति राघवेन्द्रप्रसादतः। ॐ श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताद्भावितान्नित्यमिष्टार्थास्युर्न संशयः हन्तु नः काजजान् दोषानात्मात्मीयसमुद्भवान् सर्वानपि पुमर्थांश्च ददातु गुरुरात्मवित् इति कालत्रगे नित्यम् प्रार्थनाय यः करोति सः इहामुत्राप्त सर्वेष्टो मोदतेनात्र संशयः अगम्यमहिमालोके राघवेन्द्रो महायशाः।
श्रीमद्भवदुग्धाब्धिचन्द्रोऽवतु सदा नघः सर्वयात्राफलावात्यै यथाशक्ति प्रदक्षिणम् करोमि तव सिद्धस्य वृन्दावनगतञ्जलम् शिरसाधारयाम्यद्य सर्वतीर्थफलाप्तरे सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थज्ञानसिद्धये संसारे क्षयसागरे प्रकृतितो गाधे सदा दुस्तरे सर्वावद्यजलग्रहैरनुपमैः कामादिभङ्गाकुले नानाविभ्रमदुर्भ्रमेमितभयस्तोमादिफेनोत्कटे दुःखोत्कृष्टविषयसमुद्धर गुरो मामग्नरूपम् सदा राघवेन्द्रगुरुस्तोत्रम् यः पठेद्भक्तिपूर्वकम् तस्य कुष्ठादिरोगाणाम् निवृत्तिस्त्वरया भवेत् अन्धोऽपि दिव्यदृष्टिः स्यादेडमूकोऽपि वाक्पतिः पूर्णाजुः पूर्णसम्पत्तिस्तोत्रस्यास्य जपाद्भवेत् यः पिबेज्जलमेतेन स्तोत्रेणैवाभिमन्त्रितम् तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात् यद्बृन्दावनवासाद्य पङ्गुः खञ्जोऽपि वाजनः स्तोत्रेणानेन जः कुर्यात् प्रदक्षिणनमस्कृते स जङ्घालो भवेदेव गुरुराजप्रसादतः सोमसूर्योपरागे च पुष्यार्कादिसमागमे योऽनुत्तममिदम् स्तोत्रमष्टोत्तरशतम् जपेत् भूतप्रेतपिशाचादिपीडा तस्य न जायते एतत्स्तोत्रम् समुच्चार्य गुरोर्बृन्दावनान्तिके दीपसंयोजनाज्ञानम् पुत्रलाभो भवेद्ध्रुवम् परवादिजयो दिव्यज्ञानभक्त्यादिवर्धनम् सर्वाभीष्टप्रवृद्धिः स्यान्नात्र कार्या विचारणा राजचोरमहाव्याघ्रसर्पनक्रादिपीडनम् न जायतेऽस्य स्तोत्रस्य प्रभावान्नात्र संशयः यो भक्त्या गुरुराघवेन्द्रचरणद्वन्द्वम् स्मरन् यः पठेत् स्तोत्रम् दिव्यमिदम् सदा न हि भवेत्तस्या सुखम् किञ्चन किन्त्विष्टार्थसमृद्धिरेव कमलानाथप्रसादोदजात् कीर्तिर्दिग्विदिता विभूतिरतुला साक्षी हयास्योऽत्र हि इति श्रीराघवेन्द्रार्य गुरुराजप्रसादतः कृतम् स्तोत्रमिदम् पुण्यम् श्रीमद्भिर्ह्यप्पणाभिधैः पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजताम् कल्पवृक्षाय नमताम् कामधेनवे आपादमौलिपर्यन्तम् गुरूणामाकृतिम् स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः दुर्वादिध्वान्तरवजे वैष्णवेन्दीवरेन्दवे श्रीराघवेन्द्रगुरवे नमोऽत्यन्तदयालवे मूकोऽपि यत्प्रसादेन मुकुन्दशयनायते राजराजायते रिक्तो राघवेन्द्रम् तमाश्रये गुरुश्रीराघवेन्द्रार्य त्वामहम् शरणम् गतः आयुरारोग्यमैश्वर्यम् दत्त्वा त्वम् रक्ष रक्ष माम् गुरुश्रीराघवेन्द्रार्य त्वामहम् शरणम् गतः ज्ञानम् भक्तिम् च वैराग्यम् दत्त्वा त्वम् रक्ष रक्ष माम् इति श्रीमदप्पणाचार्य विरचित श्रीराघवेन्द्रस्तोत्रम् अह
हरिः ॐ। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ श्रीहरिवायुगुरुभ्यो नमः। ॐ श्रीविश्वम्भरमूर्तये नमः। ॐ श्रीमहासरस्वत्यै नमः। ॐ श्रीसद्गुरुचरणारविन्दाभ्यां नमः। अथ श्रीराघवेन्द्रध्यानम्। ॐ तप्तकाञ्चनसङ्काशमक्षमालाङ्कमण्डलम् दोर्भ्यां दधानं काशारवसनं राममानसम् योगीन्द्रतीर्थवन्द्याङ्घ्रिं तुलसीरामभूषितम् ज्ञानभक्तितपः पूर्णं ध्यारेत् सर्वार्थसिद्धये। अथ श्रीराघवेन्द्रस्तोत्रम्। ॐ श्रीपूर्णबोधगुरुतीर्थपजोऽब्धिपारा कामारिमाक्षविषमाक्षशिरःस्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्सु हंसा देवालिसेवितपराङ्घ्रिपयोजलग्ना जीवेशभेदगुणपूर्तिजगत्सु सत्त्वनीचोच्च भावमुखनक्रगणैः समेता दुर्वाद्यजापतिगिलैर्गुरुराघवेन्द्रवाग्देवतासरिदमो विमलीकरोतु। श्रीराघवेन्द्रः सकलप्रदाता स्वपादकञ्जद्वजभक्तिमद्भ्यः अघाद्रिसंभेदनदृष्टिवज्रः क्षमासुरेन्द्रोऽवतु मां सदायम्। श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणाल्लब्धसमस्तसम्पत् देवस्वभावो दिविजद्रुमोऽयमिष्टप्रदो मे सततम् स भूयात्। भव्यस्वरूपो भवदुःखतूलसङ्घाग्निचर्यः सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेशो दुरत्यजोपप्लवसिन्धुसेतुः निरस्तदोषो निरवद्यवेषः प्रत्यर्थिमूकत्वनिदानभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निर्जितभव्यशेषः सन्तानसम्पत्परिशुद्धभक्तिविज्ञानवाग्देहसुपाटवादीन् दत्त्वा शरीरोत्थसमस्तदोषान् हत्वा सनोऽव्याद्गुरुराघवेन्द्रः यत्पादोदकसञ्चयः सुरनदीमुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत्प्रख्यातपुण्यावहः दुस्तापत्रगनाशनो भुवि महावन्ध्यासु पुत्रप्रदो व्यङ्गस्वङ्गसमृद्धितो ग्रहमहापापापहस्तं श्रये यत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायितमानसारे यत्पादपद्मपरिकीर्तनजीर्णवाचस्तद्दर्शनम् दुरितकाननदावभूतम् सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमद्भवदवर्धनः विजयीन्द्रकराब्जोत्थसुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो यतिराड्गुरुर्मे स्याद्भजापहः ज्ञानभक्तिसुपुत्रायुर्यशश्रीपुण्यवर्धनः प्रतिवादिजगस्वान्तभेदचिह्नादरो गुरुः सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतः श्रीशः समुपेक्षितभावजः
अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते दजादाक्षिण्यवैराग्यवाक्पाटवमुखाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते अज्ञानविस्मृतिभ्रान्तिसंशयापस्मृतिक्षयाः तन्द्राकम्पवचःकौण्ठ्यमुखाजेचेन्द्रियोद्भवाः दोषास्तेनाशमायान्ति राघवेन्द्रप्रसादतः ॐ श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताद्भावितान्नित्यमिष्टार्थास्युर्न संशयः हन्तु नः काजजान् दोषादात्मात्मीयसमुद्भवान् सर्वानपि पुमर्थांश्च ददातु गुरुरात्मवित् इति कालत्रये नित्यम् प्रार्थनायः करोति सः इहामुत्राप्त सर्वेष्टो मोदतेनात्र संशयः अगम्यमहिमा लोके राघवेन्द्रो महायशाः श्रीमद्भवदुग्धाब्धिचन्द्रोऽवतु सदा नघः सर्वयात्राफलावाप्त्यै यथाशक्तिप्रदक्षिणम् करोमि तव सिद्धस्य वृन्दावनगतम् जलम् शिरसाधारयाम्यद्य सर्वतीर्थफलाप्तये सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थज्ञानसिद्धये संसारे क्षयसागरे प्रकृतितो गाधे सदा दुस्तरे सर्वावद्यजलग्रहैरनुपमैः कामादिभङ्गाकुले नानाविभ्रमदुर्भ्रमे मितभयस्तोमादिफेनोत्कटे दुःखोत्कृष्टविशेषमुद्धर गुरो मामग्नरूपम् सदा राघवेन्द्रगुरुस्तोत्रम् यः पठेद्भक्तिपूर्वकम् तस्य कुष्ठादिरोगाणाम् निवृत्तिस्त्वरया भवेत् अन्धोऽपि दिव्यदृष्टिस्यादेडमूकोऽपि वाक्पतिः पूर्णाजुः पूर्णसम्पत्तिस्तोत्रस्यास्य जपाद्भवेत् यः पिबेज्जलमेतेन स्तोत्रेणैवाभिमन्